देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ॐ शान्तिः शान्तिः शान्तिः। मणिन् क्वनिप् वनिप् विच् इत्येतेषां चतुर्णां प्रत्ययानां विधायकं सूत्रम् अद्य अस्माभिः विचारणीयं वर्तते। अन्येभ्योऽपि दृश्यन्ते। अन्येभ्योऽपि दृश्यन्ते। अन्येभ्यः पंचमी विभक्तेः बहुवचनम्। अपि अव्ययम्। दृश्यन्ते इति क्रियापदम्। अन्येभ्यः धातुभ्यः अपि एते प्रत्ययाः दृश्यन्ते। एतद् यत् प्रकृतं सूत्रम्, एतस्मात् सूत्रात् पूर्वम् एकं सूत्रमासीत्। आतो मनिन् क्वनिप् वनिपश्च। आतो मनिन् क्वनिप् वनिपश्च। आकारान्तात् धातोः मनिन् क्वनिप् वनिप् एते प्रत्ययाः स्युः इति सूत्रमासीत्। तत्र केवलम् आकारान्तात् धातोः एव एते प्रत्ययाः विहिताः, किन्तु आचार्याः सम्प्रति वदन्ति अन्येभ्यः धातुभ्यः अपि एते प्रत्ययाः दृश्यन्ते, दर्शनविषयाः भवन्ति। एते प्रत्ययाः केवलम् आकारान्तात् धातोः एव एते प्रत्ययाः भवन्ति इति विहितं, किन्तु अन्यस्मात् धातोः अपि एते प्रत्ययाः दृष्टिगोचराः भवन्ति। दृष्टिगोचर इत्युक्ते श्रुतिगोचराः भवन्ति। दृश्यन्ते ते प्रत्ययाः। सूत्रस्य अर्थं ज्ञातवन्तः भवन्तः? केवलम् आकारान्तात् धातोः एव पूर्वम् एते चत्वारः प्रत्ययाः विहिताः चतुस्सप्ततितमे सूत्रे। किन्तु अस्मिन् सूत्रे आचार्याः वदन्ति आकारान्तेभ्यः ये अन्ये धातवः, इत्युक्ते ये आकारान्ताः धातवः न सन्ति, हलन्तः धातवः वा आकारं विहाय अन्ये ये अजन्ताः धातवः, तेभ्यः अपि एते प्रत्ययाः भवन्ति। किम् एते प्रत्ययाः दृश्यन्ते। एते प्रत्ययाः कुत्रचित् श्रुतिविषयाः भवन्ति। अन्येभ्यः धातुभ्यः अपि एते प्रत्ययाः दृश्यन्ते श्रूयन्ते। आकारान्तेभ्यः धातुभ्यः नित्यं भवन्ति। तेषां तु भवत्येव, तत्र विवादः नास्ति, किन्तु अन्येभ्यः धातुभ्यः कुत्रचित् एते प्रत्ययाः दृश्यन्ते, सर्वत्र न दृश्यन्ते इति। कश्चन पदार्थः वर्तते, प्रायेण स कस्मिंश्चित् प्रान्ते अस्ति, किन्तु अन्यत्रापि दृश्यते। सेवफलानि सन्ति, कश्मीरप्रान्ते भवन्ति इति कथनं, किन्तु अन्यस्मिन् प्रान्ते अपि दृश्यन्ते। अन्यस्मिन् प्रान्ते दृश्यन्ते इत्युक्ते सर्वत्र सन्ति इति न, कुत्रचित् दृष्टिगोचराणि भवन्ति। कानि? सेवफलानि तु सर्वत्र गोचराणि, किन्तु सेवफलस्य ये वृक्षाः, ते वृक्षाः अन्यत्रापि कुत्रचित् दृष्टिगोचराः भवन्ति इति। यथा तथैव अनेन अयं नियमः न कर्तव्यः यत् ते वृक्षाः सर्वत्र भवन्ति। तथैव न कोऽपि वृक्षः वर्तते यः सर्वत्र वर्तते। प्रायेण कश्चन वृक्षः कुत्रचित् भवति, कश्चन वृक्षः कुत्रचित् न भवति। बब्बुल वृक्षस्य बब्बुल नामकवृक्षः महाराष्ट्रप्रान्ते 90% बब्बुल वृक्षाः सन्ति न वा? यदि सामान्यरूपेण वयं दृष्टिपातं कुर्मः तर्हि कश्चन बब्बुल नामकवृक्षः वर्तते एव। नीमवृक्षः सन्ति एव। अत्र तु नीमवृक्षः प्रायेण न दृश्यते, अधिकं न दृष्टिगोचरः भवति। आम्रवृक्षाः बहवः सन्ति, बिल्ववृक्षाः बहवः सन्ति। इत्युक्ते केचन वृक्षाः कस्मिंश्चित् एव प्रान्ते भवन्ति, किन्तु अन्यत्रापि दृश्यन्ते। यथा
तथैव एते चत्वारः प्रत्ययाः आकारान्तात् धातोः एव विहिताः, ततोपि अन्यस्मात् धातोः अपि एते प्रत्ययाः दृष्टिगोचराः भवन्ति। एते प्रत्ययाः सन्ति, इति प्रत्ययाः दृश्यन्ते। के प्रत्ययाः? मनिन्, क्वनिप्, वनिप्, विच् इति चत्वारः प्रत्ययाः धातोः स्युः। कस्मात् धातोः? आकारान्तात् अतिरिक्तात् धातोः। आकारान्तेभ्यः अतिरिक्ताः ये धातवः तेभ्यः अपि एते प्रत्ययाः भवन्ति, दृष्टिगोचराः भवन्ति। सर्वदा भवन्ति इति न, किन्तु कुत्रचित् दृष्टिगोचराः भवन्ति एते प्रत्ययाः। यथा उदाहरणं दीयते, श्रीहिंसायां धातुर्वर्तते श्री, क्रियादिगणस्य धातुः अस्ति श्री, अस्मात् धातोः मनिन् प्रत्ययः दृश्यते शर्मा इति ब्राह्मणानाम् उपनाम वर्तते न वा, शर्मा इति। अयमेव वर्तते अभिषेक शर्मा इति, शर्मा इति नाम। श्रीणाति इति शर्मा, हिंसां करोति भवति शर्मा इति। यज्ञे ये पशुयागाः भवन्ति स्म, तत्र पशूनां हिंसाकरणाय ये ब्राह्मणाः नियुक्ताः भवन्ति स्म, तेषाम् उपनाम शर्मा इति वर्तते स्म। तेषाम् अग्रे ये जाताः ते सर्वे शर्मा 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 इति अभवन्। भजनलाल शर्मा यथा वर्तते इदानीं। श्री हिंसायां धातोः मनिन् प्रत्ययः दृश्यते। सुपसर्गपूर्वकात् श्री धातोः मनिन् प्रत्यये कृते सति श्री मनिन्, मनिन् प्रत्ययस्य मन अवशिष्यते। श्री अयं धातुः सेट् वर्तते, अनिट् वा? सेट् अस्ति। दीर्घरीकारान्ताः धातवः सर्वे सेटः एव भवन्ति। ऊद्रीदन्तैर्यौतिरुक्ष्णु शीं स्नुनुक्षु ष्विडीं षिः व्रीं व्रीभ्याञ्च विजयिकाचो निहताः स्मृताः। अयं धातु सेट् वर्तते। अतः अस्मात् धातोः वलादि आर्ध धातुके प्रत्यये परे सति इडागमः स्यात्। वलादि आर्ध धातुकस्य इडागमः स्यात्। अत्र इडागमः प्राप्तः, किन्तु तस्य निषेधाय सूत्रमग्रिमं प्रवर्तते। स्थितिः कीदृशी आसीत्? सुश्रीमन्, सुश्रीमन्। अत्र इडागमे प्राप्ते सति निषेधाय सूत्रमिदम् अग्रिमं प्रवर्तते। नेड् वशीकृति, नेड् वशीकृति, न इत्याव्ययम्। इट् इति प्रथमा विभक्ते एकवचनं, वशी सप्तमे एकवचनं, कृति इत्यपि सप्तमी विभक्ते एकवचनं। वशीकृति सप्तमी विभक्तिर्वर्तते अत्र, किन्तु षष्ठ्यर्थे सप्तमी। प्रायेण सूत्रेषु विभक्ति विपर्यासः दृश्यते। बहुषु स्थलेषु या विभक्तिः अपेक्षिता तदपेक्षया अन्यस्याः विभक्तेः प्रयोगः बहुत्र दृश्यते सूत्रेषु। यथा अत्र षष्ठी विभक्ति अपेक्षिता आसीत्, वशः कृतः, किन्तु सप्तमी विभक्ति योजिता। वस्तुतः वशः कृत इति भवेत्, तर्हि अर्थः भवेत् वशन्तकृत्। तस्मिन् इति तस्मा किं वर्तते, तदा दावलग्रहणे परिभाषा का वर्तते? यस्मिन् विधिस्तदा दावलग्रहणे इति। तत् अत्र वशी इति कथनेन वशादि कृति, वशादि कृतप्रत्ययानाम्। अन्यथास्तु वशी इति तु सप्तम्यन्तं समीचीनं, किन्तु यदि कृत इति षष्ठ्यन्तं भवेत् चेत् तत्र विशेषण विशिष्य भावे समस्या भवेत्। अन्यथा या विभक्तिर् यल्लिङ्गं यद्वचनं, या च विभक्तिः विशेषस्य तल्लिङ्गं तद्वचनं सैव विभक्तिः विशेषणस्य, सैव विभक्तिः। अतः अत्र वशः कृतः इति कृते सत्यपि
समस्या भवेत् तदन्तविधेय प्रसङ्गः। यदि वशीकृतः इति तु न भवितुं शक्नोति। अतः उभयपदयोः पाणिनिमहर्षिणा सप्तमीविभक्तौ प्रयोगः कृतः, किन्तु अत्र षष्ठ्यन्तार्थः भविष्यति। वशीकृति वशादे कृतः इट् न स्यात्। वशादि ये कृतप्रत्ययाः। वशादि इत्युक्ते वश् प्रत्याहारः वर्तते। अय व वकारात् आरभ्य जबगडतश् शकारपर्यन्तम् अयं प्रत्याहारः। अस्मिन् प्रत्याहारे कति वर्णाः आगच्छन्ति? व र ल इति यकारं विहाय अन्तस्थवर्णाः सन्ति। पञ्चमवर्णः, चतुर्थवर्णः, तृतीयवर्णः, पञ्चदश, त्रय, अष्टादश वर्णाः वर्तन्ते। एते ये अष्टादश वर्णाः ते आदौ सन्ति। येषां कृतप्रत्ययानां तेषां कृतप्रत्ययानाम् इडागमः न स्यात् इति निषिध्यते। इडागमस्यानेन निषेधः क्रियते। एतेषाम् इडागमः न स्यात्। वशादि कृतप्रत्ययानाम् इडागमः न स्यात्। पूर्वमहं विषयं निष्कास्य पुनः तस्मात् पलायनं कृतवान्। वशीकृति इत्यत्र षष्ठ्यर्थे सप्तमी इति पूर्वम् उक्तवान्, किन्तु वशी इत्यत्र तु सप्तम्यर्थे एव सप्तमी अपेक्षिता वर्तते तदादिविधिकरणाय। पुनः अग्रे कृतः इत्यत्र षष्ठीविभक्ति अपेक्षिता। यदि अत्र पञ्चम्यन्तं किमपि पदं स्यात् तर्हि वशीकृति इति सप्तमी अपि समीचीना भविष्यति। धातोः परे वशादि ये कृतप्रत्ययः तेषाम् इडागमः न स्यात् इति अत्र अध्याहारं कृत्वा। वशादि कृतप्रत्ययाः कस्मात् भवन्ति? धातोरेव भवन्ति। सर्वे कृतप्रत्ययाः धातोः भवन्ति न वा? कृतप्रत्ययाः धातोः भवन्ति। सर्वे कृतप्रत्ययाः धातोः भवन्ति, तर्हि वशादि कृतप्रत्ययाः कस्मात् भवन्ति? धातोरेव भवन्ति। धातोः इति पञ्चम्यन्तं पदं वर्तते, वशीकृति इति सप्तम्यन्तं पदम् अस्ति न वा? तर्हि अत्र उभयनिर्देशः वर्तते। पञ्चमनिर्देशः, पञ्चमनिर्देशश्च। उभयनिर्देशे पञ्चमनिर्देशः बलीयान् भवति, बलवत्तरः भवति। तेन अत्र यद्यपि सप्तमीविभक्तिर्वर्तते, किन्तु षष्ठी विभक्ति अर्थः अत्र भविष्यति। यतः धातोः परे इडागमः न स्यात्। धातोः परे इडागमः न स्यात् इति पञ्चमीविभक्त्यानुसारेण अर्थः। सप्तमीविभक्त्यानुसारेण वशादि कृति प्रत्यये परे सति पूर्वस्य इडागमः न स्यात् इति अर्थः। वस्तुदृष्ट्या पूर्वस्य इडागमः प्राप्तः एव नास्ति, ततोपि अत्र उभयनिर्देशस्य यदि वयं विचारं कुर्मः तदा समाधानाय अत्र वशीकृति इति सप्तमीविभक्तेः प्रयोगं पाणिनिमहर्षिः कृतवान्। स समीचीनः अपि भाति, असमीचीनोऽपि प्रतिभाति। समीचीनः अतः प्रतिभाति यतः अत्र वशी इति वशादि अयम् अर्थः ग्रहणीयः अस्ति। वशी इत्यनेन वशादिः अयम् अर्थः। अयम् अर्थः कदा आगच्छति? सप्तमी विभक्तेः प्रयोगे सति तदादिविधिर्भवति। यदि अत्र सप्तमी विभक्तिः न स्यात् तर्हि तदादिविधिर्भवेत्? तदादिविधिर्न भवेत्। तदादिविधिः तु कर्तव्यः वर्तते, अतः सप्तमी विभक्तिः योजिता। किन्तु सप्तमी विभक्तेः यदि वयम् अर्थम् अत्र घटयितुम् इच्छामः तदा अर्थः भवेत् वशादि कृति प्रत्यये परे सति। वशादि कृति प्रत्यये परे सति पूर्वस्य इडागमो न स्यात्। अयम् अर्थः। इडागमस्य निषेधः वशादिकृतप्रत्ययानां कर्तव्यः। वशादिकृतप्रत्ययेभ्यः ये पूर्वं वर्तते
तस्य इडागमस्य निषेधः कर्तव्यः। वशादि वशादिकृत प्रत्ययानाम् इडागमः न स्यात् इति निषेधः कर्तव्यः। तस्य कृते सप्तमी विभक्ति न षष्ठी विभक्ति अपेक्षिता वर्तते। वशादिकृत प्रत्ययानाम् इडागमो न स्यात्, वशादिकृत प्रत्ययानां षष्ठी विभक्तिर्वर्तते, अर्थः षष्ठी विभक्तिः स्वीक्रियते। तर्हि किं षष्ठी विभक्तिः एव समीचीना इति विचारे सति पुनः अन्यः किं वर्तते प्रतिबन्धः अत्र वर्तते, तदादि विधिर्न न भवेत्। षष्ठी विभक्ते प्रयोगे सति तदादि विधिर्न भवेत्। अतः किं तत्र वर्तते, यद्यपि कुत्रचित् लिखितं स्यात्, मयापि लिखितम्, अद्य न दृष्टवान् अहं, षष्ठ्यर्थे सप्तमी, अत्र या सप्तमी वर्तते सा षष्ठ्यर्थे वर्तते इति। किन्तु षष्ठी विभक्तेः अर्थः तु विवक्षितः। तर्हि किं षष्ठी विभक्तेः प्रयोगे सति समीचीनता भवेत्? न भवेत्, समीचीनता न स्यात्, तदादिविधिः हि कथम्? अतः अस्तु, अनन्तरम् अहम् अस्मिन् विषये सम्यक् विचारयित्वा वदिष्यामि। सम्प्रति केवलम् अयमेव अर्थः ग्रहणीयः भवद्भिः। वशादि कृतः इत्युक्ते षष्ठी विभक्तेः अर्थः कृतः। सूत्रे सप्तमी विभक्तिर्वर्तते, अर्थः स्वीकृतः षष्ठी विभक्तेः। वशादेः कृतः, वश प्रत्याहारः आदौ यस्य कृतप्रत्ययस्य, सकृतप्रत्ययः वशादिः, तस्मात् वशादेः, वशादेः कृतः, वशादि कृतप्रत्ययात् इट न स्यात्। एकवचनं कृतं, जातौ एकवचनं, पंचमी है। हाँ, पंचमी एव विभक्ति, षष्ठी षष्ठ्यन्तं तदेव भवति। वशादेः कृतः, वशादेः कृतप्रत्ययस्य इट न स्यात्। स्थितिः अस्माकम् आसीत् श्री मन, श्री मन श्री हिंसायां धातुः, अत्र मन प्रत्ययस्य इडागमः प्राप्तः। ज्ञायते? श्री मन, अत्र कस्य इडागमः प्राप्तः? मन प्रत्ययस्य, मन इति प्रत्ययस्य इडागमः प्राप्तः। यतः मन प्रत्ययः वलादिः वर्तते, आर्धधातुकसंज्ञकः अस्ति, आर्धधातुकस्येड् वलादिः। सूत्रेण मन प्रत्ययस्य इडागमः प्राप्तः, किन्तु सः मन प्रत्ययः वशादिः वर्तते। मन मकारः वश प्रत्याहारे आगच्छति न वा? वशादिः यः कृत प्रत्ययः, तस्य इडागमः अनेन सूत्रेण निषेधितः, तेन अत्र इडागमः न भविष्यति। अतः श्री मन अत्र इडागमः न भवति। सार्वधातुकार्धातुकयोः सूत्रेण गुणः भवति। गुणे सति शर् मन, प्रातिपदिकं किं? शर्मन्। सूपसर्गः वर्तते सु शर्मन्। अस्य प्रातिपदिकस्य प्रथमा विभक्तौ एकवचनं भवति सुशर्मा इति, नान्तस्य उपधाया दीर्घः भवति। सुशर्मा, सुशर्मा अस्य अर्थः कः वर्तते? सुष्ठु शृणाति, शोभनं शृणाति, सम्यक् प्रकारेण हिंसां करोति, स भवति सुशर्मा इति। अन्यस्मात् धातुः मनिन् प्रत्ययः दर्शितः। इदानीं क्वनि प्रत्ययः प्रदर्शते? अत्र समासः भवति सुशर्मा। हाँ, तत् भवत्येव, उपसर्गेण सह प्रादिसमासः वर्तते। केन सूत्रेण? उगति प्रादयः, प्रादिसमासः तत्र कर्तव्यः। सुष्ठु श्रीणाति इति सुशर्मा, तत्र अयमेव समासः, अन्यः नास्ति, अपरः समासः। प्रातरित्वा, प्रातः इत्वा इणगतौ धातुर्वर्तते। इणगतौ धातोः क्वनि प्रत्ययः कुत्रचित् दृश्यते। क्वनि प्रत्ययस्य वन अवशिष्यते। ककारस्य संज्ञा भवति लशक्व तद्धिते।
पकारस्य हलन्त्यम् इकार उच्चारणार्थः कः प्रत्यय अवशिष्टः? वन वन। वन इ वन। वन इणगतौ धातोः ईकारः इ वन। इ वन। अत्र क्वणिप् प्रत्यय पित् वर्तते। क्वणिप् प्रत्यय पित् अस्ति। इणगतौ धातुः ह्रस्वः वर्तते, ह्रस्वान्तः वर्तते। अतः अत्र ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तुक् आगमः भवति। क्वणिप् प्रत्यय कित् वर्तते, अतः गुणस्तु न भवति। अतः ह्रस्वान्तमङ्गं तेन ह्रस्वान्तस्य अङ्गस्य तुक् आगमः भवति। तुकागमे सति इत् इणगतौ धातौ तुकागमः इत् आद्यन्तौ टकितौ सूत्रेण अन्तिम अवयवः भवति। इत् अग्रे वर्तते वन। इत् वन प्रातिपदिकं भवति इत्वन्। इत्वन् प्रातिपदिकस्य प्रथमा विभक्तौ किं रूपम्? इत्वा। इत्वा इत्वानौ इत्वानः इत्वानम् इत्वानौ इत्वनः इत्वना। अग्रे दीर्घः न भवति। इत्वना इत्वभ्याम् इत्वभिः। इत्वा। इत्वा अस्य कः अर्थः? एति गच्छति इति इत्वा। यः प्रातः इत्वा, यः प्रातः काले गच्छति स भवति प्रातरित्वा। प्रातः काले गमनस्वभावः, गमनशीलः वा गच्छति सः प्रातरित्वा। अत्र कः प्रत्ययः प्रदर्शितः? क्वणिप् प्रत्ययः। आकारान्तात् धातोः अतिरिक्तात् अपि अयं प्रत्ययः प्रदर्शितः। तृतीयः प्रत्ययः वर्तते वणिप्। वणिप् विच् इति प्रत्ययाः सन्ति। एतौ प्रत्ययौ अवशिष्टौ। इदानीं वणिप् प्रत्ययस्य उदाहरणं प्रदर्श्यते। वि उपसर्गपूर्वकः जनि प्रादुर्भावे धातुर्वर्तते। जनि जन् अवशिष्यते धातोः। वि उपसर्गः जन्, अग्रे वणिप् प्रत्ययः भवति। वणिप् प्रत्ययस्य वन् अवशिष्यते। जन् वन्। जन् वन् इति स्थितिः। अत्र जन धातोः अनुनासिकस्य स्थाने जन धातौ अनुनासिकः वर्णः वर्तते। नकार अनुनासिकः वर्तते। तस्य अनुनासिकस्य स्थाने आकार आदेश विधानाय सूत्रम् अग्रिमं प्रवर्तते। विट् प्रत्यये परे सति वा वणिप् प्रत्यये परे सति अनुनासिकस्य आकार आदेश विधानाय सूत्रम् अग्रिमं प्रवर्तते। विड्वणोरनुनासिकस्यात्। विट्वणोः सप्तमी विभक्तेः द्विवचनम्। अनुनासिकस्य षष्ठी विभक्तेः एकवचनम्। आत् प्रथमा विभक्तेः एकवचनम्। विट् प्रत्यये परे सति अयं प्रत्ययः छन्दसि एव भवति। विट् प्रत्ययः लोके अयं प्रत्ययः न भवति। विट् प्रत्यये परे सति वणिप् प्रत्यये परे सति अनुनासिकस्य आत् अनुनासिकस्य स्थाने आकार आदेशः स्यात्। जन वन इति स्थितिः। जन वन वणिप् प्रत्यये वर्तते। तस्मिन् परे सति जन धातोः अनुनासिकस्य स्थाने आकार आदेशः भवति। अनेन सूत्रेण आकार आदेशे सति ज आ वन इति स्थितिः। तदनन्तरम् अकः सवर्णे दीर्घः सूत्रेण दीर्घे सति जकार को दीर्घ होगा ना? जकारस्य दीर्घः भवति वा? नहीं कि जाके अकार को। ज आ अत्र सवर्ण दीर्घे सति जा। अग्रे प्रत्यय वर्तते वन। किं न ज्ञायते वा? ज आ वन। आकारः वर्तते ज धातु अकारः। उभयोः सवर्ण दीर्घे सति जा वन प्रातिपदिकं
जावन् उपसर्ग वर्तते वि विजावन् इति प्रातिपदिकं वनि प्रत्ययान्तं विजावन् इति प्रातिपदिकम् विजावन् प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने किं रूपम् विजावा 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 नौ विजावा नः विजावानं जन धातु सेट् अस्ति अनिट् वा धातु सेट् नान्तेषु मन्य हनि द्वौ अयं धातु सेट् वर्तते तैडागम अत्र अपि प्राप्तः किमर्थं न अभवत् ईडागमः भवान् वदतु अजय महोदय वा सागर महोदय वा नेड् वशीकृति अयं वनि प्रत्ययः वशादिः वर्तते वा न तर्हि कथं निषेधः वन प्रत्यय हुआ है ना तो शादी नहीं वन प्रत्यय वशादि वर्तते देखो है क्या नहीं देखो है क्या नहीं क्यों नहीं है तर्हि अत्र निश्चयपूर्वकं भवन्तः वदन्तु अत्र सन्ति इति मां दर्शयतु दर्शयन्तु भवन्तः कथं तत्र वश् वकार एव मध्यमः कश्चन वर्णः स्यात् तर्हि संशयः भवेत् अधः उपरि द्रष्टव्यं तदा वश् प्रत्याहारे वकारः आगच्छति न वा आगच्छति अयं किं संशयस्य विषयः वर्तते वा किं वन् प्रत्ययवशादिः अस्ति तर्हि अत्र नेड् वशीकृति इति सूत्रेण इडागमस्य निषेधात् इडागमः न जातः विजावन् इति प्रातिपदिकं अस्य विग्रहवाक्यं किम् विशेषेण जायते विजायते विशेषेण जायते इति विजावा इति यद् सम्यक् प्रकारेण उत्पन्नं भवति कश्चन स भवति विजावा अभवत् कः प्रत्ययः अत्र सागर महोदय वनि प्रत्ययः कस्मात् धातुः बीज धातुः वनि प्रत्ययः जनि प्रादुर्भावे अस्मात् धातोः वनि प्रत्ययः नकारः कुत्र गतः जन धातु नकारः कुत्र वर्तते अनेन सूत्रेण अनुनासिकस्य स्थाने आकारादेशः अतः ज आ सवर्णदीर्घे सति जा अग्रे वन् प्रत्ययः विजावन् अग्रे अपरम् इतोपि एकम् उदाहरणं प्रदर्शते ओण्ड्रि अपनयने धातुर्वर्तते कः धातुः ओण्ड्रि अपनयने अपनयनम् इत्युक्ते छिपाना अयम् अर्थः भवति हटाना छिपाना अयम् अर्थः वर्तते ओण्ड्रि धातोः वनि प्रत्यये कृते सति ओण्ड्रि धातो ओड् कः अवशिष्यते ओण्ड्रि धातो ओड् ओडति वादिगणस्य धातु ओणति ओणतः ओणन्ति अस्मात् धातोः वनि प्रत्यये कृते सति ओण् वन् स्थितिः कीदृशी ओण् वन् तदनन्तरं विड्वणोरनुनासिकः स्यात् सूत्रेण वनि प्रत्यये परे सति अनुनासिकस्य आकार आदेशः भवति ओड् नकारस्य स्थाने आ भवति ओ आ अग्रे वनि प्रत्यय वर्तते ओ आ अत्र कः सन्धिर्भवेत् वो आ ओकारात् आकारः परे वर्तते सन्धिः कः भविष्यति एचो यवायाव इति सूत्रेण अत्र आवादेश अवादेशः भवति अव अग्रे आ अवा अव अग्रे आ आदेशस्य आकारः अवा अग्रे वनि प्रत्ययस्य वन् अवावन् प्रातिपदिकं किं भवति अवावन् अवावन् प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने किं रूपम् अवावा अत्र विग्रहवाक्यं किं वर्तते अवावा
लौकिकविग्रहः कीदृशः भवति अत्र अवावा विग्रहवाक्यं कीदृशम् कः धातुर्वर्तते अत्र ओण्ड्रि ओण्ड्रि अपनयने धातोः लट् लकारे किं रूपं वादिगणस्य धातु अयम् ओनति इति ओणति इति अवावा ओणति इति अवावा चोरयति इति निलीयते क्षिपाना अस्मिन् अर्थे वर्तते धातुः ओणति इति अवावा अभवत् एतत् अवावा अत्र कः प्रत्ययः वन कस्मात् धातुः ओन्ली ओण इति धातुः ओण धातोणकारः कुत्र गतः विट् विट् वनोर् नासिकस्य अर्थस्य सूत्रेण अत्र आकारादेशः अभवत् चतुर्थः प्रत्ययः वर्तते विच् प्रत्ययः अस्य सूत्रस्य एकं यद् उदाहरणं विट् प्रत्यये परे सति छान्दसं वर्तते किन्तु अस्ति उदाहरणम् अब्जाः अद्भ्यः जायन्ते इति अपजाय अब्जाः जनधातुः विट् प्रत्यये कृते सति विट् प्रत्ययस्य सर्वापहारी लोपः भवति तदनन्तरं किं भवति जन् इत्येव अवशिष्टम् अद्भ्यः जायन्ते तदनन्तरं किं भवति जन् धातोः अनेन सूत्रेण आकारादेशः भवति विट् वनो रणुनासिकस्यात् सूत्रेण विट् प्रत्यये परे सति जन धातोः अनुनासिकस्य स्थाने आकारादेशः सवर्णदीर्घे सति जा किं कृदन्तं जातं जा पृष्ठे वर्तते अप् अद्भ्यः जा अपभ्यस् जा अपभ्यस् जा इति अलौकिकविग्रहवाक्यं सर्वस्य प्रातिपदिकसंज्ञायां सत्यां प्रातिपदिकसंज्ञकस्य सुपप्रत्ययस्य लुक् भवति अप जा का स्थितिः अप जा तदनन्तरं पकारस्य स्थाने जलां जशोन्ते सूत्रेण पकारः भवति अब जा किं प्रातिपदिकम् अब जा इति प्रातिपदिकम् अस्य प्रातिपदिकस्य प्रथमाविभक्तौ एकवचने किं रूपम् अब्जाः गोजाः ऋतजाः अद्रिजाः इति उदाहरणानि सन्ति तत्र समासः अद्भ्यः तद् एतस्मात् जाताः इति अपजाः उपपदं यदि भवेत् तर्हि उपपदसमासः अन्यथा अत्र तदेव समासः कर्तव्यः कर्तृकरणे कृता बहुलम् इति अनेनैव समासः विधातव्यः भवेत् अद्भ्यः जायन्ते इति अब्जाः अभवत् अग्रे विच् प्रत्ययस्य उदाहरणम् अस्माभिः द्रष्टव्यं रुषरिष हिंसायां धातुर्वर्तते रुषरिष हिंसायां रुष धातोः विच् प्रत्यये कृते सति रुष् विच् पुगन्तलघुपदस्य च सूत्रेण गुणः भवति रोष् विच् विच् प्रत्ययस्य अपि सर्वापहारी लोपः भवति बकारस्य अनन्तरं लोपः कर्तव्यः पूर्वं तु चकारस्य हलन्त्यम् इकारः उच्चारणार्थः वकारः अवशिष्टः प्रत्यये वकारः वर्णः अवशिष्टः तस्मिन् परे सति इडागमः प्राप्तः किन्तु नेड् वशीकृति सूत्रेण निषेधितः तथा च अवशिष्टः प्रत्ययस्य यः वकारः तस्यापि लोपः भवति केन सूत्रेण वेरपृक्तस्य अपृक्तप्रत्ययस्य अपृक्तसंज्ञकः यः वकारः वि इत्यस्य यः वकारः तस्य लोपः भवति सूत्रेण लोपे सति रोष् इति केवलं प्रकृति एव अवशिष्टा
प्रत्ययः सर्वथा गतः रोष अस्यैव इदानीं भवति प्रातिपदिक संज्ञा रोष प्रातिपदिक संज्ञायां सत्यां प्रथम पुरुषस्य एकवचने सुप्रत्ययः आगच्छति तस्य सुप्रत्ययस्य हलिङ्ग्याभ्यो दीर्घात् सूतिस्य पृक्तं हल् सूत्रेण लोपः भवति रोष इत्येव अवशिष्टं रोष षकारस्य हलां जशोन्ते सूत्रेण डकारादेशः भवति रोड किं जातं रोड वावसाने सूत्रेण विकल्पेन चर्त्वे कृते सति रोट रोड रोट रोड अस्य विग्रहवाक्यं किम् रोषति रेषति इति रोट अस्यापि सह एव अर्थः यः हिंसां करोति रोषति रुष वादिगणस्य धातुः रोषति रेषति इति रोट रेषति इति रेट ऋष धातोः विच् प्रत्यान्तं रूपं किं रेट इति रोट रेट हिंसां करोति ज्ञातमेतत् रोट अग्रे किं रूप कथं रूपाणि भवन्ति रोट रोट रोड आगे रोषौ रोषः रोषौ रोषः रोषं रोषौ रोषः रोषा रोडभ्यां रोडभिः रोषे रोडभ्यां रोडभ्यः अनेन प्रकारेण अग्रे गणसंख्याने धातुर्वर्तते अस्मादपि विच् प्रत्ययः भवति दृश्यते गणधातोः विच् प्रत्यये सति या णिच् वर्तते तस्य तु अणेरणिटि इति सूत्रेण लोपः भवति गणधातु चुरादिगणीयः णिच् तु वर्तते एव तेन सह सुपसर्गः सुगण अग्रे वर्तते विच् विच् प्रत्ययस्य सर्वापहारी लोपः भवति सुगण इति यद् प्रकृति वर्तते या प्रकृति सा एव अवशिष्यते प्रत्ययः सर्वथा लुप्तः भवति किन्तु एकवारं प्रत्ययः जातः अतः तस्य अर्थः तु तत्र वर्तते एव यः लुप्यते स यः शिष्यते स लुप्यमानार्थाभिधायी यः शिष्यते यः अवशिष्टः वर्तते सः यस्य लोपः जातः तस्य अर्थम् अभिदधाति कथयति तस्य अर्थस्य कथनं करोति अतः अत्र सुगण प्रत्ययः लुप्तः किन्तु प्रत्ययस्य अर्थः वर्तते प्रत्ययस्य कः अर्थः वर्तते कः अर्थः वर्तते प्रत्ययस्य कस्मिन् अर्थे अयं प्रत्ययः सुगण कस्मिन् अर्थे भवति अयं प्रत्ययः बह्वी जटिला शङ्का वर्तते भीषणः प्रश्नः कर्तृते भवति कर्तरीकृत इति सूत्रेण प्रत्ययस्य अर्थः कः वर्तते कर्ता अर्थः वर्तते स अर्थः अत्र तिष्ठति अतः सुगणयति इति सुगण यः सम्यक् गणनां करोति गणितज्ञः वर्तते ज्योतिषाचार्यः वर्तते स भवति सुगण स्मर्यते वा सुगण शब्दः कुत्रचित् पूर्वं गतः सुगणषष्ठः सुगणीशः सुगणषष्ठः तत्र गमो रस्वादचि गमो नित्यं तत्र सुगणीशः इति गतं सुगणषष्ठः अपि गतः न वा सुगण गणितज्ञः षष्ठः तत्र गतः वा सुगणषष्ठः तत्र न स्यात् सः सुगणषष्ठः सुगणषष्ठः तत्र भवति तत्र वर्तते वा अन्यत्र गणकुक्कुसरि गुणोः कुक्तुक् सूत्रे तथा कुक्तुक् आगमः गुणोः कारणकारस्य टुक् आगमः भवति अत्र न विकल्पेन सुगणषष्ठः हाँ चलामः अग्रे पिप् प्रत्ययः अपि विधीयते पिप् च पिप् प्रथमायाः एकवचनं च इति अव्ययम्
अयमपि प्रत्ययः दृश्यते, अयं प्रत्ययोपि दृश्यते। सर्वेभ्यः धातुभ्यः सोपपदेभ्यः निरुपपदेभ्यश्च उपपदेन सह धातवः भवन्तु, उपपदेन रहिताः धातवः भवन्तु। सर्वेभ्यः धातुभ्यः लोके वेदे च सर्वत्र क्विप् प्रत्ययः दृश्यते। क्विप् प्रत्ययः सर्वत्र दृश्यते इति अत्र तेभ्यः प्रत्ययेभ्यः पृथक् विधानम् अस्य प्रत्ययस्य, क्विप् प्रत्ययस्य पृथक् विधानं कृतम्। ते प्रत्यया तु केवलं किं वर्तते, अष्टाध्यायी मया न आनीता अद्य। क्विप् च सूत्रात् पूर्वम् आकारान्तात् धातुः तु प्रत्ययः विहिता एव। विजूपे छन्दसि तत्र विच् प्रत्ययः विहितः यज धातुः, तथा च मणिप् क्वणिप् वणिप् एते प्रत्ययाः आकारान्तात् धातुः विहिताः सन्ति। अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण चतुर्णां प्रत्ययानां परामर्शः कृतः। विच् मणिप् क्वणिप् वणिप् एते प्रत्ययाः अन्येभ्योऽपि भवन्ति। अन्येभ्योऽपि इत्युक्ते त्रयः प्रत्ययाः आकारान्तात् अतिरिक्तेभ्यः धातुभ्यः भवन्ति। मणिन् क्वणिप् वणिप् एते प्रत्ययाः कीदृशात् धातोः विहिताः, आकारान्तात् धातोः विहिताः। एते त्रयः प्रत्ययाः अन्येभ्यः अपि धातुभ्यः भवन्ति, आकारान्तात् अतिरिक्तेभ्यः धातुभ्यः अपि भवन्ति। विच् प्रत्ययः कस्मात् विहितः, यज धातुः विहितः। अत्र अवेयजः यज धातोः विच् प्रत्ययः विहितः, स अपि अन्यस्मात् अपि भवति। विच् प्रत्ययः अन्यस्मात् धातुरपि भवति इति उक्तम्। क्विप् प्रत्ययस्य अत्र पृथक् विधानं कृतं। क्विप् च क्विप् प्रत्ययोपि भवति। अत्र क्विप् प्रत्ययोपि सर्वेभ्यः धातुभ्यः भवति। कस्मात् भवति? सर्वेभ्यः धातुभ्यः। विधानं कस्मात् भवति? क्विप् च इति एव सूत्रम्। प्रथमं प्राक् एतस्मात् कस्मात् धातुः इत्यत्र उपरिष्टात् किमपि पदं न अनुवर्तते तथैव। यथा विच् प्रत्ययज धातुः विहितः, मणिन् क्वणिप् मणिप् प्रत्ययाः आकारान्तात् धातुः विहिताः, किन्तु अयं प्रत्ययः कस्माच्चित् विशिष्टात् धातुः न विहितः। सर्वेभ्यः अयं प्रत्ययः विधीयते कर्त्रार्थे। क्विप् च क्विप् प्रत्ययः अपि सर्वेभ्यः धातुभ्यः भवति। अत्र दृश्यन्ते अस्य पदस्य अनुवर्तनं नास्ति। सर्वेभ्यः धातुभ्यः अयं प्रत्ययः भवति। केवलं धातोः इति अधिकारः वर्तते। सर्वेभ्यः धातुभ्यः अयं प्रत्ययः स्यात् कर्त्रार्थे। सर्वेभ्यः धातुभ्यः इत्युक्ते सोपपदेभ्यः धातुभ्यः निरुपपदेभ्यः धातुभ्यः विधानं क्रियते। विधानं क्रियते अनेन। अत्र तु दृश्यते इति लिखितं। एवं वा, अयमपि दृश्यते इति लिखितं, किन्तु उपरिष्टात् अत्र अनुवृत्तिर्न वर्तते। दृश्यते इति न। दृश्यते इति कथनेन किं भवति, पूर्वं कस्माच्चित् विशेषात् धातोः अयं प्रत्ययः विहितः इति भ्रान्तिर्भवति, इति जिज्ञासा भवति। भ्रान्तिका जिज्ञासा। यदि अन्यस्मात् धातोः क्विप् प्रत्ययोऽपि दृश्यते, तर्हि अयं क्विप् प्रत्ययः पूर्वं कस्मात् धातोः विहितः इति जिज्ञासा जायते। यस्य यत्र कुत्रचित् दर्शनं भवति, यत्र दर्शनं भवति तस्य उपस्थितिः नित्यं प्राय कुत्र वर्तते, कुत्रचित् अन्यत्र वर्तते। अयम् अत्रापि दृश्यते, अयं गजः अत्र दृश्यते। अत्र दृश्यते इत्युक्ते तस्य स्थितिः अत्र नास्ति, तस्य स्थितिः वने वर्तते। यथा वने गजः तथैव ग्रामे अपि गजः दृश्यते। ग्रामे दृश्यते, ग्रामे सर्वथा नास्ति गजः, सर्वदा न वर्तते। सर्वदा तस्य निवासः कुत्र, वने।
क्विप् प्रत्ययः यदि अत्र दृश्यते इति कथ्यते चेत् अयम् अस्ति कुत्र इत्युक्ते कस्मात् अयं विहितः इति शङ्का जायते न वा इति जिज्ञासा। किन्तु उपरि तथैव किमपि सूत्रं नास्ति। येन सूत्रेण विशिष्टात् धातोः अयं पिप् प्रत्ययः विहितः स्यात्। कस्मादपि धातोः अयं प्रत्ययः न विहितः, विशिष्टात् धातोः न विहितः, अतः अस्य विधानमेव क्रियते अत्र। तर्हि वृत्तिः कथं हाँ, जाता? वृत्तौ अत्र दोषः भविष्यति, किन्तु अनन्तरम् अहं दृष्ट्वा वदिष्यामि। अत्र तु केवलम् अनुवृत्तिं दृष्ट्वा अहं वदन् अस्मि यत् कस्यापि पदस्य अनुवर्तनम् अत्र नास्ति। येन विशिष्टात् धातुः अयं विहितः भवेत्। केवलम् उपसर्गेऽपि इति एकं पदम् अनुवर्तते, उपसर्गे सत्यपि उपसर्गाभावेऽपि, छन्दसि वेदे अपि सर्वत्र भवति। हाँ, छन्दसि इति पदम् अपि अत्र अनुवर्तते। इत्युक्ते क्विप् प्रत्ययः छन्दसि भवति, लोकेऽपि भवति, चकारेण लोकेऽपि भवति। सर्वेभ्यः धातुभ्यः इत्युक्ते उपसर्गरहितेभ्यः उपसर्गयुक्तेभ्यः धातुभ्यः भवति। तथा च कथनेन छन्दसि अपि भवति, लोके अपि भवति, उभयत्र भवति। किन्तु पूर्वं कस्माच्चित् विशिष्टात् धातोः अयं विहितः इति न, अस्य अत्रैव विधानं क्रियते। अतः एव अयं प्रत्ययः स्वतन्त्रेण सूत्रेण विहितः। अन्यथा तैः चतुर्भिः प्रत्ययैः सह एव अस्यापि कथनं कर्तव्यमासीत्। अन्येभ्योऽपि दृश्यन्ते, तत्र चत्वारः प्रत्ययाः कथिताः एव, तत्र क्विप् प्रत्ययः अपि पञ्चमः वक्तव्यः आसीत्। स्वतन्त्रसूत्रस्य आवश्यकता नास्ति। क्विप् इत्युक्ते पूर्वं ये चत्वारः क्वनिप् मणिप् मनिन् क्वनिप् किं तत्र मनिन् क्वनिप् वनिप् विच् इति एते चत्वारः प्रत्ययाः यथा अन्येभ्यः धातुभ्यः दृश्यन्ते तथैव क्विप् अपि दृश्यते। तर्हि क्विप् प्रत्ययस्य पृथक् विधानकरणस्य किं प्रयोजनं, का आवश्यकता? क्विप् च इति सूत्रं मास्तु, अन्येभ्योऽपि दृश्यन्ते इति कथनेन एव क्विप् प्रत्ययस्य अपि ग्रहणं भवेत् स्यात्। किन्तु क्विप् च इति सूत्रं पृथक् लिख्यते पाणिनिमहर्षिणा, तेन एतत् सूचितं भवति अयं प्रत्ययः दृश्यते इति न, अयं प्रत्ययः विधीयते सर्वेभ्यः धातुभ्यः। क्विप् च इति सूत्रेण अयं प्रत्ययः विधीयते। अन्यतपि कुत्रचित् तु अस्ति क्विप् प्रत्ययविधायकं किमपि सूत्रं, किन्तु अत्र तु सर्वेभ्यः धातुभ्यः एव अयं विहितः। यथा क्विप् न वर्तते वा, वयं विचारं कृतवन्तः सर्वप्रातिपदिकेभ्यः क्विप् वा वक्तव्यः, स क्विप् भवति। सः तु भिन्नः प्रातिपदिकेभ्यः विहितः वा किं भवति, आचारार्थे क्विप् भवति। हाँ, स एव आचारार्थे एव, सर्वप्रातिपदिकेभ्यः आचारार्थे क्विप् भवति। कृष्णैव आचरति कृष्णति, सः क्विप् प्रत्ययः भिन्नः वर्तते। येन क्विप् प्रत्ययकृतेन किं भवति, धातुसंज्ञा भवति। सन्क्यच् काम्यच् क्यङ्क्यशौ थाचार क्विप्, आचार अर्थे यः क्विप् स भिन्नः। अत्र यः क्विप् प्रत्ययः वर्तते अनेन प्रत्ययेन धातुसंज्ञा न भवति, प्रातिपदिकसंज्ञा भवति। यथा उदाहरणं किं वर्तते अत्र पश्यामः वयम् इदानीम्। अयमपि दृश्यते इति लिखितं वृत्तौ, किन्तु अस्मिन् उपरि वयं कटाक्षं करिष्यामः यत् एषा वृत्तिः समीचीना वर्तते न वा इति। विधाने कृते सति दृश्यते इति कथनम् अनुचितं, दृश्यते न स्यात्, धातु अयं प्रत्ययः स्यात् इत्येव वृत्तिः लेखनीया, न तु दृश्यते इति। अहं किं वदन् अस्मि स्म, ज्ञायते वा सर्वं? क्विप् प्रत्ययः विधीयते सूत्रेण अनेन, न तु दृश्यते इति। दृष्टिगोचरः न भवति कस्माच्चित् धातु अयं, सर्वेभ्यः धातुभ्यः अस्य विधानं क्रियते। अस्मिन् सूत्रे अनुवृत्तिः आगच्छति। अनुवृत्तिः छन्दसि अस्य पदस्य वर्तते, उपसर्गेऽपि अस्य पदस्य अनुवृत्तिर्वर्तते, तथा च धातोः
किन्तु कस्मात् धातोः इति अकारान्तात् धातोः वा हलन्तात् धातोः वा आकारान्तात् धातुः इति पदं न अनुवर्तते अत्र। अतः अस्य विधानं कृतं सर्वेभ्यः कस्मादपि धातोः पिप् प्रत्ययः भवितुं शक्नोति। गच्छति इति गम् भवितुं शक्नोति। पिप् प्रत्ययस्य सर्वापहारी लोपः भवति, गम् इति अवशिष्यते। गम् इति प्रातिपदिकं, सुप्रत्यये सति पिप् तत्र तुक् इत्यादिकं तु न भवति। किं गम् इत्येव, गम् गमौ गमः इति अपि भवितुं शक्नोति तत्र सर्वेभ्यः धातुभ्यः। यथा उदाहरणं पश्यतु, सूत्रम् उच्चारितं वा? उच्चारितम्। अयमपि दृश्यते, अयमपि दृश्यते इति लिखितं, किन्तु अस्याः वृत्तेः वयं विचारम् अनन्तरं करिष्यामः। उखायः स्रंसते, किम् उदाहरणं दत्तमत्र? उखायः स्रंसते। उखा उखली वर्तते, खली यस्मिन् कुट्टनं क्रियते साया भवति उखा। उखायः स्रंसते, उखायः पञ्चम्यन्तं वर्तते। स्रंसु अवस्रंसने धातुर्वर्तते। स्रंसु स्रंसु धातोः पिप् प्रत्ययः केन सूत्रेण विधीयते? पिप् च इति सूत्रेण विधीयते। विधाने सति स्रंस् पिप् इति स्थितिः। स्रंस् पिप्। पिप् प्रत्ययस्य सर्वापहारी लोपः भवति, किन्तु पिप् प्रत्यये कित् वर्तते? वर्तते न वा कित्? किति प्रत्यय परे सति, हलादि किति किति प्रत्यय परे सति किं भवति? किं तत्र वर्तते? उपधायाः नकारस्य लोपः भवति। अनिदितां हल उपधायाः कीति। अनिदितां ये धातवः यानि अङ्गानि इदितानि न सन्ति तेषाम् उपधायाः हलन्तानां धातूनां, हलः यः हलन्तः धातुर्वर्तते, अनिदितम् अङ्गं वर्तते, तस्य यः उपधा भूतः नकारः तस्य स्थाने तस्य लोपः स्यात्। उपधा भूतस्य नकारस्य कदा? कितिङ्गिति प्रत्यये परे सति, क्विप् प्रत्यये परे सति किं भवति अत्र? उपधा भूतस्य नकारस्य लोपः भवति। लोपे सति स्रस्, पिप् प्रत्ययस्य तु लोपः अभवत्, स्रस्। इदानीं समासः कर्तव्यः, उखाङ्गस् स्रस्। समासे सति किं भवति? प्रातिपदिकसंज्ञकस्य सुप्रत्ययस्य लुक् भवति। लुकि सति उखास्रस् इति समस्तं पदं वा कृदन्तम् उखास्रस्। प्रथमायाः एकवचने सुप्रत्ययः आगच्छति, उखास्रस् सुप्रत्ययस्य सकारः। तदनन्तरम् अत्र किं भवति? सुप्रत्ययस्य लोपः भवति। हलिङ्ग्याभ्ये दीर्घासुतिस्य पृक्तं हल् सूत्रेण लोपे सति उखास्रस् सकारस्य स्थाने दकारादेशकरणाय वसु स्रंसु ध्वंसनुवहं दः इति सूत्रेण पदान्ते अत्र दकारादेशः भवति। स्रंस धातोः सकारस्य स्थाने दकारादेशकेन सूत्रेण ध्वंसनुवहं दः इति सूत्रेण दकारादेशे सति उकास्रद् वावसाने सूत्रेण वैकल्पिके चर्त्वे कृते सति उखास्रत् इति रूपम्। उखायाः स्रंसते इति उखास्रत् इति। तत्रापि तथैव समासः उपपदं किमपि नास्ति अत्र, वा सर्वेभ्यः इति लिखितम्, अतः इदम् उपपदम् इति मन्यामहे वयं चेत् उपपदमतिं सूत्रेण समासः, अन्यथा कर्तृकरणे कृता बहुलं सूत्रेण समासः अत्र कर्तव्यः। उखायाः स्रंसते इति उखास्रत्। उखा इत्युक्ते यत् पात्रं वर्तते तद् कुट्टनपात्रं, तस्मात् अधः पतति। स्रंसते इत्युक्ते किं भवति? पतितं भवति। तत्र अवस्रंसनं पतनं। उखायाः स्रंसते, यत् उखायाः अधः पतति, तद् यत् चूर्णं वर्तते, जलं वर्तते, शर्करा वर्तते, यत्किमपि कुट्टनसमये अधः पतति, कर्त्रार्थे एव।
चूर्णादिकं चूर्णादिकम् उखास्रति इत्युक्ते चूर्णादिकं यत् अधः पतति। पर्णात् ध्वंसते, पर्णात् ध्वंसते। यथा किं भवति, प्रातः काले पर्णेषु जलम् आगच्छति, ईषत् पतितं भवति न वा रात्रौ, आर्द्रता तत्र वर्तते। प्रातः काले पर्णेभ्यः जलम् अधः पतति न वा, पतति, तत् पर्णात् ध्वंसते। पर्णात् यद् ध्वंसते इत्युक्ते अधः पतति जलं, तत् जलं पर्णध्वत्, पर्णध्वत्। अत्र ध्वंस धातोः क प्रत्ययः, क्विप् प्रत्ययः। क्विप् प्रत्यये परे सति उपधा भूतस्य नकारस्य लोपः, क्विप् प्रत्ययस्य सर्वापहारी लोपः। तदनन्तरं पर्णेन सह तस्य समासः, प्रातिपदिक संज्ञकस्य सुपः लुक्, पर्णध्वस् इति प्रातिपदिकं। सुप्रत्यये जाते सति सुप्रत्यय हल्ग्याभ्यो दीर्घासुतिस्य पृक्तं लोप भवति। तदनन्तरं वसु स्रंसु ध्वंसनुडां दः वावसाने पर्णध्वत्, पर्णाध्वंसति पर्णध्वत्। वाहात् भ्रंशते, वाहात् भ्रंशते इति वाह भ्रट्, वाहः वहति इति वाहः, यः वहनं करोति स भवति वाहः। अश्वः, वाहः अश्वः, अत्रापि कश्चन प्रत्ययः न प्रत्यय कदाचन, वाहः धातुः, वह धातुः, वहति इति वाहः। तस्मात् भ्रंशते पतति इति वाह भ्रश् प्रातिपदिकं। किं भवति प्रातिपदिकं, वाह भ्रश्, प्रत्यय कृते सति वाह भ्रश्। प्रथमाया एकवचने सुप्रत्ययस्य लुक् भवति, लोपः भवति, वाह भ्रश्। एतदेव पदं शान्तं पदं वर्तते। कीदृशं पदं वर्तते, शान्तं। शान्तं पदं चेत् अत्र कः आदेशः भवति शान्तपदस्य, व्रश्च भ्रश्च सृज वृज यज राज भ्राज छशां शः सूत्रेण षकारः भवति, मूर्धन्य षकारः। जलां जशन्ति सूत्रेण डकारः भवति, वावसाने सूत्रेण वैकल्पिकं चर्त्वं भवति, वाह भ्रट्। वाहाद् भ्रंशते इति वाह भ्रट्, वाह भ्रड्, वाह भ्रशौ, वाह भ्रशः इति क्विप् प्रत्ययः विहितः सूत्रेण अनेन। अग्रे वर्तते णिनि प्रत्ययविधानाय जाति भिन्ने सुबन्ते उपपदे सति धातुः णिनि प्रत्ययविधानाय सूत्रं वर्तते तच्छिलादि अर्थे गम्यमाने सति। किम् एतावत्पर्यन्तमेव अत्र विश्रान्तिः। अद्य बहु निद्रा आगच्छति, कथं भो? श्वः वयम् अयं पाठं स्वीकरिष्यामः, वयं स्वीकुर्मः एतं पाठं। अतः प्रातःकाले तु गीतापाठः भविष्यति, अतः प्रातःकालीनस्य पाठस्य अवकाशः, किन्तु एतं पाठं वयं करिष्यामः। अत्रैव स्थगयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।